ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य तत्र 34 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः कानि सूत्राणि पठितानि इति चेत् तत्र सर्वादौ वर्चस्के वस्करः इति सूत्रं पठितं। नाम वर्चस्के अर्थे गम्यमाने वस्कर इति शब्दः निपात्यते इति। वर्चस्कं च इत्यस्य च अर्थः अस्माभिः दृष्टः एव। गूथं पुरीशं वर्चस्कम् अस्त्री इत्यादि कोशप्रामाण्यपूर्वकं। ततश्च अपस्करो रथाङ्गम् इति सूत्रं पठितं। रथाङ्गे गम्यमाने अपस्कर इत्यत्र सुण् निपात्यते, नाम सुट् निपात्यते इति पठितं। तदनन्तरं विष्किरशकुनो वा इत्यत्र तत्र विष्किरशब्दे अपि सुटः निपातनं तत्र विकल्पेन कृतं। विकिरः विष्किरः इति रूपद्वयं दृष्टम्। अत्रैव काशिकाकारस्यापि कस्यचित् मतस्य खण्डनं भाष्यविरुद्धत्वात् विहितं, प्रत्याख्यानं वा। तदनन्तरं सूत्रं पठितं प्रतिष्कषश्च कषेः इति। अस्य सूत्रस्य तत्र प्रतिष्कषः इत्येव उदाहरणं दृष्टं। तत्र कषेः इति धातोः ग्रहणस्य प्रयोजनमपि अस्माभिः तत्र दृष्टं। नाम यद्यपि कषेः एव कषा, तथापि नाम प्रत्युदाहरणेषु यः विचारः कृतः तत्र प्रतिकषः अश्वः इत्यत्र यद्यपि कषेः एव कषा, तथापि कषेः इति धातोः ग्रहणम् उपसर्गस्य प्रतेर्ग्रहणार्थम् इति। नाम कषि इति धातोः ग्रहणम् उपसर्गस्य प्रतेर्ग्रहणार्थम् इति। तेन धात्वन्तरोपसर्गान्न इति अस्माभिः अस्य सिद्धान्तस्य स्पष्टीकरणं कृतं। तदनन्तरं सूत्रं पठितं प्रस्कण्वहरिश्चन्द्रावृषी इति। तत्र ऋष्यर्थे गम्यमाने प्रस्कण्व इति शब्दे हरिश्चन्द्र इति च शब्दे सुटः निपातनम् अस्माभिः दृष्टं। हरिश्चन्द्र इत्यत्र तु राजर्ष्यर्थे गम्यमाने एव सुटु इति, न तु मन्त्रार्थे मन्त्रद्रष्टृत्वे गम्यमाने सुटु इत्यपि अस्माभिः दृष्टं। तदनन्तरं सूत्रं पठितं मस्करमस्करिणौ वेणुपरिव्राजकयोः। वेण्वर्थे मस्करशब्दे सुटः निपातनं दृष्टं। परिव्राजकार्थे मस्करिन् इत्यस्मिन् शब्दे सुटः निपातनं दृष्टम्। उदाहरणानि च साधितानि। ततः परं सूत्रं पठितं कास्तीराजस्तुन्दे नगरे इति। तत्र नगरार्थे गम्यमाने नगरे अभिधेये कास्तीरशब्दे सुटः, अजस्तुन्दशब्दे च सुटः तत्र निपातनम् अस्माभिः पठितं। कास्तीरम् अजस्तुन्दम् इत्यादीनि उदाहरणानि अस्माभिः ज्ञातानि पठितानि। ततः एतावान् विषयः अस्माभिः तत्र 34 पाठे पठितः। इदानीम् अग्रिमस्य अन्तिमस्य च 35 पाठस्य अस्य प्रकरणस्य आरम्भः भवति। स च आरम्भः एतेन सूत्रेण अस्माभिः क्रियते। सूत्रम् अग्रिमं भवति कारस्करो वृक्षः इति।
तत्र कास्तिराजस्तुन्दे नगरे इति पञ्चपञ्चाशं सूत्रं सत्यं। ततः अग्रिममेव सूत्रं कारस्करो वृक्षः इति। इदं तत्र गणसूत्रत्वेनपि परिगण्यमानं वर्तते। कस्मिन् गणे पठ्यते इदं तत्तु द्रष्टव्यम्। यदि पृथक् सूत्रत्वेन तु परिगणना अस्ति एव। पारस्करप्रभृतीनि च संज्ञायाम् इति अग्रे यः गणः पठनीयः वर्तते तस्मिन् गणे इदं सूत्रं गणसूत्रत्वेनपि दृश्यमानम् अस्ति इति कृत्वा, परन्तु अष्टाध्याय्यामपि अस्य पाठः दृश्यमानः अस्ति इति कृत्वा तत्र उभयथापि तत्र सङ्ख्यानिर्देशः कृतः अस्ति। पश्यन्तु भवन्तः, कारस्करो वृक्षः इत्यतः अग्रे अष्टाध्यायीसङ्ख्यायाः अपि निर्देशः कृतः वर्तते, गणसूत्रत्वेनपि निर्देशः कृतः वर्तते। तत्र नाम उभयत्र सूत्रस्य प्रयोजनं किमपि अस्ति वा न वा तत्तु वयं द्रक्ष्यामः। अस्तु, ततः कथयति अग्रे। सूत्रार्थः ज्ञातव्यः वर्तते। तदर्थं कारस्करः इति प्रथमान्तं पदम् इति स्पष्टीकर्तव्यं, वृक्षः इत्यपि प्रथमान्तं पदम् इत्यपि स्पष्टीकर्तव्यम्। उदाहरणं तु नाम सूत्रार्थस्तु व्याख्यात्रा नोक्तः, मूले उक्तः, मूले अपि नोक्तः, स्पष्टः अस्ति अतः नोक्तः। नाम कारस्करः इत्यस्मिन् शब्दे सुटः निपातनं भवति वृक्षार्थे गम्यमाने इति अस्माभिः अवगन्तव्यम्। एवं किल। सुडागमस्य निपातनम् अत्र भवति इत्यर्थः कारस्कर इति शब्दे। विग्रहं प्रदर्शयति व्याख्याता किं कारं करोति इति विग्रहः। तत्र अग्रे कथयति क्रियो हेतुताच्छील्ये इत्यादिना सूत्रेण क्रियो हेतुताच्छील्ये कथं समग्रं सूत्रं विस्मर्यते। क्रियो हेतुताच्छील्ये क्रियो हेतुताच्छील्यानुलोमेषु एवं रीत्या तेन सूत्रेण अत्र कः प्रत्ययः ट इति प्रत्ययः। नाम कार इति द्वितीयान्ते उपपदे सति कृधातोः टप् प्रत्ययः, अतः ट इत्यस्य अकारः अवशिष्यते, टकारस्य इति संज्ञा भवति। टित्करणं तु स्त्रीत्वे तत्र टिड्ढण इत्यनेन ङीपः लाभाय अस्तु। एवं तर्हि अत्र कार इत्यवस्थायां सुडः आगमः भवति मध्ये, निपात्यते, सुडागमः निपात्यते, अतः कारस्कर इति तत्र रूपं भवति सिद्धं। सस्य ऋत्वे विसर्गे सति कारस्करः इति कश्चन वृक्षविशेषः, तस्य नाम इदम्। अस्तु, मूले इतोपि किमपि उक्तं कारं करोति इति कारस्करवृक्षः। अन्यत्र कारकरः नाम वृक्षार्थः यत्र नास्ति तत्र तु कारकरः इति भवति इत्यर्थः। अग्रे कथयति, किं कथयति मूले, केचित्तु कस्कादिषु इदं पठन्ति इति। कस्कादिगणः अस्माभिः सन्धिप्रकरणे पठितः खलु। न तु किम् अग्रे किं कथयति, केचित् कस्कादिषु इदं पठन्ति न तु सूत्रेषु। नाम सूत्रे अष्टाध्यायीसूत्रत्वेन अस्य परिगणनं नास्ति, प्रायः काशिकायाम् एवं स्यात्। यतः काशिकायाः व्याख्यानपरके ग्रन्थे प्रथमावृत्ति इत्याख्ये ग्रन्थे श्रीमता ब्रह्मदत्तजिज्ञासुवर्येण रचिते ग्रन्थे अपि इदं सूत्रं न दृश्यते। अस्तु, तथापि काशिका एकवारं द्रष्टव्या। भवतु, तर्हि
अत्र ग्रन्थकारः किं कथयति, केचित् तु कस्कादिषु इदं पठन्ति, न तु सूत्रेषु, न सूत्रेषु इति। अतः कस्कादिषु अस्य पाठसामर्थ्यात् तत्र तद् सुटः निपातनं, तस्य विसर्गः, तदनन्तरं सकारादेशादिकं तत्र कस्कादिगणपाठे पाठसामर्थ्यात् विदधति केचन विद्वांसः इत्यर्थः। प्रकृते तु पृथक् सूत्रेण एव अस्य पाठः कृतः वर्तते, किञ्च पारस्करप्रभृतीनि संज्ञायाम् इत्यत्रापि इति गणे अपि इदं सूत्रं दृश्यमानम् अस्ति। तच्च वयम् उत्तरसूत्रपठनवेलायां स्पष्टीकरिष्यामः, यदा गणपाठं द्रक्ष्यामः, पठिष्यामः इति। एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रम् आरभ्यते। अग्रिमं सूत्रं भवति, अन्तिमं च सूत्रम् अस्य प्रकरणस्य भवति, पारस्करप्रभृतीनि च संज्ञायाम् इति। तत्र पारस्करप्रभृतीनि इति प्रथमाविभक्तेः बहुवचनान्तः प्रयोगः, च इति अव्ययं, संज्ञायाम् इति सप्तमीविभक्तेः एकवचनान्तं पदम्। पारस्करः प्रभृतिः येषां तानि पारस्करप्रभृतीनि, नाम कश्चन गणः वर्तते इत्यर्थः। बहुव्रीहिः नाम अस्मिन् पदे बहुव्रीहिः समासः वर्तते। कस्मिन् पदे? पारस्करप्रभृतीनि इत्यत्र। सुट्कात् पूर्वः इत्यतः सुट् लभ्यते, संहितायाम् इति अधिकारस्तु वर्तते एव। तत्र करणात् प्राक् सूत्रार्थः यद्यपि स्पष्टः एव वर्तते, नाम अत्र पश्यन्तु, मूले उक्तम्, एतानि ससुट्कानि निपात्यन्ते नाम्नि। नाम्नि नाम संज्ञाविशेषे गम्यमाने। नाम नाम संज्ञा, संज्ञा नाम नाम इति। ससुट्कानि निपात्यन्ते नाम पारस्करप्रभृतिगणे पठितानि यानि शब्दस्वरूपाणि तानि ससुट्कानि निपात्यन्ते। अस्तु, तर्हि गणाभिमुखाः भवामः। गणे के शब्दाः सन्ति इति एकवारं गणपाठं कृत्वा आगच्छामः। गणपाठस्य आरम्भः एवं भवति, पारस्करो देशः, कारस्करो वृक्षः इति। कारस्करो वृक्ष इति सूत्रत्वेन पठितं खलु पूर्वं, तद् अत्रापि दृश्यते। रथस्य नदी अथवा रथस्था नदी इत्यपि दृश्यते। विष्कुः प्रमाणं, किष्किन्धा गुहा। अग्रे तत्र एकं सूत्रमस्ति, गणसूत्रमस्ति, तद् अत्रापि अस्माभिः पठिष्यते अग्रे। तद्बृहतो करपथ्योश्चोरदेवतयोः सुट् तलौपश्च इति। तदनन्तरं प्रात्तुं पत्तौ गविकर्तरी इति अपि गणसूत्रान्तरमेव वर्तते इति पारस्करादिः। तदनन्तरम् एकं वार्तिकम् आगमिष्यति, प्रायस्य चित्तिचित्तयोः सुडस्कारो वा इति। एवं रीत्या पारस्करप्रभृतिगणः एवं भवति। अस्तु, अग्रे गच्छामः। किं कथयति व्याख्याता? पारस्कर इति तत्र उदाहरणं दत्तं। पारस्करः पारङ्करोति इति विग्रहः, पूर्ववट्टः नाम पूर्ववत् टप्रत्ययः अत्र भवति, क्रियं हेतुताच्छील्यानुलोमेषु इत्यनेन इति अभिप्रायः। आं, तर्हि उपपदसमासे सति अत्र तदेव पारकर एतावत्पर्यन्तं यदा प्राप्ताः भवामः समासप्रक्रियां कृत्वा, तदनन्तरमत्र सुटः सुडागमस्य निपातनं भवति। अतः पारस्कर सुसस्य रुत्वविसर्गे सति पारस्करः इति सिद्ध्यति। समीचीनम्। अपरं रूपं किम् अस्ति? किष्किन्धा। किष्किन्धा गुहा इत्यपि खलु पठितं तत्र, अतः तदुदाह्रियते। विग्रहं दर्शयति। किं किमपि किमपि अथवा किं किमपि वानरसैन्यं धत्ते इति किष्कन्धा इति। रामायणे प्रसिद्धा काचिन् नगरी
अथवा गुहाविशेषः इति जानीमः वयं। तत्र किं किम् इति शब्दद्वयात् तत्र शब्दद्वयपूर्वकात् धा धातोः तत्र कप् प्रत्ययः इति उच्यते। किं शब्दस्य द्विः प्रयोगः अपि अत्र निपातनवशात् ज्ञातव्यः। अतः मूलावस्थायां किं धत्ते इत्यपि वक्तुं शक्नुमः, किं दधाति इति वा। अतः किं धा इत्यवस्थायां किं शब्दस्य निपातनवशात् द्वित्वं, किं किं धा। तदनन्तरम् आतोपसर्गे कः इत्यनेन कप् प्रत्ययः, किं किं धाक। तदनन्तरं धा इत्यत्र विद्यमानः यः आकारः तस्य लोपः आतोलोप इति च। किं किं ध आ, किं किं धा, किं नैव कप्रत्ययान्तत्वात् तु किं किं ध इत्येव आगच्छति। ततः परं कथयति व्याख्याता टाप् प्रत्ययः, किं किं ध, किं किं ध आ सवर्णदीर्घः, किं किं धा। अग्रे कथयन्नस्ति निपातनात् किमो द्वित्वम्। आमां, नाम अस्माभिः पूर्वमेव कृतं, परन्तु व्याख्याता अधुना कथयन्नस्ति। अस्तु, तर्हि अस्यैव क्रमानुसारं गच्छामः। निपातनात् किमः द्वित्वं, नाम किम् इत्यस्य द्वित्वं भवति निपातनात्। अतः किं किं धा इति लभ्यते। तदनन्तरं मलोपः, नाम किं किम् इत्यत्र नाम पूर्वकी इति यः वर्तते खलु, तस्य मकारस्य लोपः किम् अवशिष्यते, कि किं धा। मकारस्य अनुस्वारः तु भवत्येव, कि किं धा। तदनन्तरं सुट्, नाम कि किम् अनयोः मध्ये सुडागमः, कि किस् किं धा। तदनन्तरं षत्वं किष् किं धा, षत्वमपि एतेन निपातनवशात् ज्ञातव्यं। किष् किं धा, समीचीनं, सिद्धं। सुप्रत्ययः तस्य लोपः किष्किन्धा। अग्रे कथयति रूढशब्दाः एते कथञ्चित् व्युत्पाद्यन्ते, नाम रूढाः शब्दाः संस्कृतवाङ्मये व्यवहृताः, रूढ्या लब्धाः, कथञ्चित् एते पारस्करप्रभृतिगणे संस्थाप्य व्युत्पाद्यन्ते इत्यर्थः। येषाम् अवयवार्थो न विचारणीयः, नाम येषाम् एकैकस्य अवयवस्य अयमर्थः एतमर्थमादाय किम् अस्य अपेक्षितः अर्थः लभ्यते वा न, तथा न विचारः क्रियते। यतः रूढेषु शब्देषु अवयवार्थप्राधान्यं न भवति। कथञ्चित् तेषां निपातनम् इत्येव लक्ष्यं भवति, निपातनात् साधुत्वम् इत्येव लक्ष्यं भवति इत्यर्थः। कथञ्चित् व्युत्पादनं क्रियते इत्यर्थः। अतः तादृशाः शब्दाः अत्र पारस्करप्रभृतिगणे पठिताः इत्यर्थः। समीचीनम् इति तत्र उदाहरणद्वयं प्रदाय तदनन्तरं वार्तिकं पठ्यते। वार्तिकत्वेन पाठः क्व दृश्यते इति तु द्रष्टव्यं, कदाचित् भाष्ये स्यात् वा इति अथवा अन्यत्र स्यात् वा इति। यतः अधुनैव अस्माभिः अग्रे यद् वार्तिकत्वेन पठ्यमानं वर्तते तत् अन्यत्र नाम तद् गणपाठे गणसूत्रत्वेन अपि अस्माभिः दृष्टम्। अतः समीचीनम्। अस्तु, वार्तिकम् अथवा गणसूत्रम् एवं भवति। कथं भवति पश्यन्तु। तद्बृहतोः करपत्योश्चोरदेवतयोः सुट् तलोपश्च इति उच्यते। आम्, तर्हि वार्तिकस्य पदच्छेदः अर्थश्च द्रष्टव्यः। समीचीनं। तद्बृहतोः इति षष्ठीविभक्तेः द्विवचनं। तदनन्तरं तद्बृहतोः आमां षष्ठी द्विवचनं पश्यामः। षष्ठी अस्ति वा न वा द्रक्ष्यामः। कुतः? सत्यं, षष्ठी एव अस्ति, अग्रे स्पष्टी भविष्यति। तच्च बृहच्च, तद्बृहतौ अथवा तद्बृहती तयोः, तद्बृहतोः इति।
तत्र प्रकृतिपदानुकरणं कृतं वर्तते बृहत् इत्यस्य निर्देशार्थम्। अथवा प्रकृतिपदानुकरणस्य अपेक्षा नास्ति खलु, यतः बृहत् इति शब्दः न अव्ययभूतः, अतः एवमपि प्रयोगः भवितुम् अर्हति। अस्तु, नाम तद् अपि च बृहत् इति प्रातिपदिकद्वयमत्र विवक्षितं। तद् इति सर्वनामगणे प्रसिद्धम् अस्ति एव, बृहत् इति बृहदाकारार्थे अपि शब्दः प्रसिद्धः एव। अग्रे कथयति करपत्योः इत्यत्र सप्तमी वर्तते, समीचीनं। करश्च पतिश्च करपति तयोः करपत्योः इति। तदनन्तरं चोरदेवतयोः इत्यत्रापि सप्तमी वर्तते, करपत्योः इत्यत्र निमित्तसप्तमी वर्तते, नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति उपतिष्ठते। तद्बृहतोः इत्यत्र षष्ठी वर्तते, अलोन्त्यस्य इति उपस्थास्यते। चोरदेवतयोः इत्यत्र तु विषयगतसप्तमी वर्तते, नाम चोरार्थे देवतार्थे च क्रमशः गम्यमाने इत्यर्थः। सुट् नाम सुट् निपात्यते, तदनन्तरं तलोपश्च तकारस्य लोपः अपि निपात्यते इत्यर्थः। एवं किल। अग्रे कथयति तात्पूर्वं चर्त्वेन दकारो बोध्यः इति। नाम तलोपश्च इति अस्य अर्थः कः, नाम वार्तिके यः तकारः वर्तते खलु, ततः पूर्वं चर्त्वेन तकारोपि अस्ति इत्यर्थः। एवं किल। चर्त्वेन नाम तत्र नाम चर्त्वेन दकारोपि अस्ति इत्यर्थः, नाम दकारः अपि अस्ति परन्तु चर्त्वं विधाय तस्य तकारः भवति, तकारानन्तरं तस्य लोपानन्तरं तलोपश्च इति रूपं मूले दृश्यते इत्यर्थः। एवं खलु। तर्हि वस्तुतः वार्तिकस्य स्वरूपं किं तद् एवं वर्तते। कथं तद्बृहतोः करपत्योश्चोरदेवतयोः सुट् दतलोपश्च इति, तत्र द इत्यपि वर्तते। एवं खलु। यतः तद् इत्यस्मिन् शब्दे दकारस्य लोपः कर्तव्यः अस्ति, अपि च बृहत् इत्यस्य शब्दस्य तकारस्य लोपः कर्तव्यः अस्ति अग्रे। न वार्तिकस्य अर्थस्तु ज्ञास्यते। अधुना वार्तिकस्य अर्थं कुर्मः, ततः पूर्वं व्याख्याता किमपि कथयन् अस्ति वा इति पश्यामः। तद्बृहतोः अग्रे कथयति पारस्करादिगणसूत्रमेतद्, नाम गणसूत्रमस्ति इत्येव कथयति, परन्तु मूले तु अत्र वार्तिकपाठः दृश्यते। कथं तद् ससङ्ख्यं च पाठः दृश्यते, तत्तु द्रष्टव्यम्। अस्तु भवतु नाम, क्वचित् वार्तिकत्वेनापि पाठः स्यात्। भवतु नाम। अग्रे किं कथयति तात् पूर्वमपि, नाम तलोपश्च इत्यत्र तकारात् पूर्वम् इत्यर्थः, नाम दकारोपि अस्ति तत्र। एवं खलु। तच्चर्त्वेन तत्र तस्य चर्त्वं जातं, परन्तु चर्त्वानन्तरं न दृश्यमानम् अस्ति तद् इत्यर्थः। एवं किल। तस्य लोपः जातः इति इत्यर्थः। हलो यमाञ्यमि लोपः भवति वा। सुट् इत्यत्र टकारात् परः यः तत्र यं, सुट् इति टकारः यः हल्, तस्मात् परतः यः यं, तवर्णः यं प्रत्याहारेऽन्त्र भवति वा। यमगणनं न, तत्र तु नान्त्र भवति खलु। तर्हि झरोझरि सवर्णे इत्यनेन किमुच्यते, तद्वा द्रष्टव्यं खलु। तदपि लोपविधायकमेव किल। सत्यं हलः उत्तरस्य झरः झरि सवर्णे परतः लोपः भवति, अन्यतरस्यां विकल्पेन भवति इत्यर्थः। सत्यं झरोझरि सवर्णे इत्यनेन दकारः यः चर्त्वेन लब्धः, नाम खरिच इत्यनेन यः दकारः अत्र पूर्वम् अस्ति सः चर्त्वेन यः लब्धः, तस्य विकल्पेन लोपः भवति। तकारः अपि अत्र लेखितुं शक्यते, क्लेशो नास्ति। नाम चर्त्वेन यः तकारः नाम विकल्पेन लोपः भवति खलु, अतः तकारद्वयमपि लेखितुं शक्नुमः। परन्तु तकारद्वयं यदि लिख्यते तर्हि भ्रमः स्यात्। यथा तद् इति तु तकारान्तः शब्दः नास्ति, तद् इति तु तत्र दकारान्तः एव शब्दः वर्तते खलु। अथवा स्पष्टतार्थं दकारस्य निवेशः अपि कर्तुं शक्यते स्म, परन्तु स्वतन्त्रस्य ऋषेः नियन्तुम् अशक्यत्वात्
परन्तु अत्र व्याख्यानेन ज्ञायते तत्र दकारोऽपि अस्ति इति। अतः एतावत् उक्त्वा व्याख्याता तु तत्र उदाहरणे प्रविशति। वयं वार्तिकस्य अर्थम् आदौ जानीमः। वार्तिकस्य अर्थः कः वर्तते नाम तद् इति शब्दः, बृहद् इति च शब्दः यः वर्तते, तस्मात् परतः यदा कर इति शब्दः अपि च पति इति शब्दः भवति, नाम तद् अत्र यथासङ्ख्यं सम्बन्धः वर्तते। तद्शब्दात् परतः यदा करशब्दः भवति तदा मध्ये सुडागमः भवति। एवं खलु तस्करः इति रूपम् अग्रे साधयिष्यते। एवमेव बृहत् इति शब्दात् परतः यदा पति इति शब्दः भवति तदापि मध्ये सुट् निपात्यते। समीचीनम्। अन्यत् कार्यं किं? सुट् अग्रे तलोपश्च अर्थात् दतलोपश्च, नाम तद् इत्यस्य दकारस्य लोपः भवति, बृहत् इत्यस्य तकारस्य लोपः भवति इत्यर्थः। अतः अग्रे तस्करः बृहस्पति इत्यादीनि रूपाणि साधयिष्यन्ते इत्यर्थः। तदेव मूले स्पष्टतार्थम् उक्तवान् एव किं तद्बृहतोः दकारतकारौ लुप्येते, नाम तद् इत्यस्य दकारः लुप्यते अपि च बृहत् इत्यस्य तकारः लुप्यते इत्यर्थः। करपत्योः सुट् नाम करशब्दे परतः पतिशब्दे परतः एव एषा व्यवस्था, दकारलोपव्यवस्था अपि च तकारलोपव्यवस्था, अपि च तयोः सुडागमः स च टित्वात् आद्यवयवत्वेन तिष्ठति। कथयति चोरदेवतयोः इति समुदायोपाधिः इति। एवं खलु, नाम तत्र नाम चोरः अपि च नाम चोरार्थे गम्यमाने देवतार्थे च गम्यमाने। नाम चोरार्थः देवतार्थश्च तत्र समुदायात् चोरार्थः अथवा देवतार्थः तत्र निर्गम्यमानः स्यात्। एवं किल। नाम अर्थः कः? नाम चोरार्थः अत्र कदा गम्यते? यदा तद् अपि च कर अनयोः द्वयोः समुदायात् अपि च सुटः अपि विधानात्, एतावतः द्वयोः शब्दयोः समुदायादेव तत्र चोरार्थः गम्यमानः स्यात्। केवलस्य तदिति शब्दस्य चोरार्थः यथा न स्यात्। एवं खलु। अपि च देवतार्थः अपि तत्र बृहत् इति शब्दात् परतः यदा पतिशब्दः भवति अनयोः द्वयोः समुदायादेव तत्र नाम देवतार्थः गम्यमानः स्यात् इति अर्थः। नाम चोरदेवतयोः इति समुदायोपाधिः, नाम समुदायस्य एषा उपाधिः वर्तते, न तु नाम शब्दसमुदायस्य इत्यर्थः, न तु केवलस्य तद् इति शब्दस्य एव चोरार्थः अथवा कर इत्यस्य एव शब्दस्य चोरार्थः। एवमेव न केवलस्य तत्र बृहत् इत्यस्य एव देवतार्थः अथवा पति इत्यस्य एव देवतार्थः, उभयोः मेलने सत्येव तत्र क्रमशः एतौ अर्थौ तत्र एतयोः अर्थयोः गम्यमाने तत्र सुट् दलोपः तलोपो वा तत्र निपात्यते इत्यर्थः। एवं खलु। तर्हि तद् शब्दात् परतः करशब्दः यदा भवति तस्य सुटि सति चोरार्थः गम्यते अथवा चोरार्थे गम्यमाने एषा व्यवस्था। एवमेव बृहत् इति शब्दात् पतिशब्दः परतः भवति, तकारलोपः भवति, सुडागमः भवति, तत्र देवतार्थः गम्यते अथवा देवतार्थे गम्यमाने एषा व्यवस्था इत्यर्थः। समीचीनम्। इदानीं व्याख्यां प्रति आयान्तु। किं कथयति? तच्चौर्यं करोति इति विग्रहः। एवं खलु। तत् नाम तत् करोति इत्यस्मिन् अर्थे अत्र कृ इति धातोः किं यत्तद् बहुषु क्रियोज् विधानम् इत्यनेन सूत्रेण अच् प्रत्ययः भवति। तद् कृ अ धातोः गुणः सार्वधातुकारधातुकयोः तद् क अर आ मेलनेन तद् करा इति जायते। तदनन्तरम् एतेन वार्तिकेन गणसूत्रेण वा तद्बृहतोः करपत्योश्चोरदेवतयोः सुट्तलोपश्च इत्यनेन
तद् इत्यस्य दकारस्य लोपः। एवं खलु। अपि च कर इत्यस्य सुडागमः। त स कर तस्कर सुसस्य ऋत्वविसर्गे सति तस्करः इति रूपं सिद्ध्यति इत्यर्थः। व्याख्यात्रा उक्तमेव तच्चौर्यं करोति इति विग्रहः क्रियों हेतुताच्छील्ये इति टः। एषः टप् प्रत्ययं कथयन्नस्ति। किञ्यत्तद् बहुषु क्रियोजविधानम् इत्यनेन वार्तिकेनापि अस्य सिद्धिः अच प्रत्ययान्ततया अपि भवितुम् अर्हति इति व्याख्यान्तरात् मया उक्तं। प्रकृते तु क्रियों हेतुताच्छील्यानुलोमेषु इति टप् प्रत्ययद्वारा अपि उपपदसमासे सति इदं सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रिमः प्रयोगः अत्र बृहस्पतिः इति। बृहस्पतिः इत्यत्र तदेव बृहती वाक् तस्याः पतिः। बृहति नाम वाक् इत्यस्य नामान्तरं तस्याः पतिः बृहस्पतिः इति भवति इत्यर्थः। तर्हि बृहत्याः वाक् इति विग्रहे क्षन्तव्यं बृहत्याः पतिः इति विग्रहे तत्र कुक्कुट्यादीनामण्डादिषु इति पुंवत्वं तेन पुंवत्वविधानं क्रियते। बृहति इत्यस्य स्थाने बृहत् इति लभ्यते। नाम ङीपः निवृत्तिः भवति इत्यर्थः। ङीपः वा ङीषो वा। तदनन्तरं किं लभ्यते बृहत् पति। बृहत्पति इत्यवस्थायां प्रकृतवार्तिकेन केन तद्बृहतोः करपत्योश्चोरदेवतयोः सुट्तलोपश्च तकारलोपः। अतः बृहपति पति इत्यस्य च सुडागमः बृहस्पति बृहस्पति सुसस्य ऋत्वविसर्गे सति बृहस्पतिः इति रूपं सिद्ध्यति। समीचीनम्। अग्रे उच्यते वाग्हिबृहति तस्य एष पतिः इति छन्दोगब्राह्मणं। नाम छन्दोगब्राह्मणे एवं रीत्या तत्र दृश्यते। नाम बृहति वाक् बृहति इति शब्दस्य वाक् इत्यर्थः तत्र ब्राह्मणे दृश्यते इति ब्राह्मणग्रन्थे दृश्यते इति तत्र तस्य प्रमाणं ददाति। वाग्हिबृहति तस्य एष पतिः कः बृहस्पतिः इति छन्दोगब्राह्मणे उक्तम्। समीचीनम्। एतावान् विशेषः एतद्वार्तिकगतः अथवा एतत् सूत्रपाठगतः। इदानीम् अस्य प्रकरणस्य अन्तिमं वार्तिकं वयं पठामः। तच्च अन्तिमं वार्तिकं भवति प्रायस्य चित्तिचित्तयोः इति अस्ति। चित्तिश्च चित्तञ्च चित्तिचित्ते तयोः चित्तिचित्तयोः इति सप्तमी विभक्तेः द्विवचनं वर्तते। निमित्तसप्तमी अत्र भवति इत्यर्थः। तत्र प्रायस्य इति षष्ठ्यन्तं चित्तिचित्तयोः इति सप्तम्यन्तम्। अग्रे कथयति गणसूत्रमिदं। परन्तु गणसूत्रत्वेन पाठः मम सविधे तु वार्ते नाम यत्र गणसूत्रं गणपाठः यत्र वर्तते तत्र अस्माभिः गणपाठे अस्य दर्शनं न कृतं। परन्तु वार्तिकत्वेन पृथक् पाठः दृश्यते। अस्तु गणपाठे कदाचित् एतेनापि दृष्टं स्यात् इति भाति। भवतु। तर्हि कः अर्थः इति चेत् प्रायशब्दः यः वर्तते तस्मात् परतः चित्ति इति शब्दः यदि भवति अथवा चित्त इति शब्दः यदि भवति तर्हि तत्र चित्ति इत्यस्य अथवा चित्त इत्यस्य सुडागमः यः भवति सः अत्र निपात्यते अथवा विधीयते। उदाहरणे साक्षात् प्रविशति व्याख्याता कथयति प्रायस्य चित्तिः चित्तं वा इति विग्रहः। एवं चित्तिः नाम तदेव शोधनपरकं कर्म इति। प्रायशब्देन अत्र पापिनः ग्रहणं क्रियते अथवा पापस्य ग्रहणं क्रियते। तत्र अग्रे कथयति किं प्रायः पापं विजानीयात् चित्तं तस्य विशोधनं। सत्यं
चित्तिः नाम शोधनं विशोधनं चित्तं च चित्तमपि शोधनम् अथवा विशोधनम् इति। प्रायः नाम पापम्, अतः पापस्य विशोधनं प्रायश्चित्तिः अथवा प्रायश्चित्तम् इत्यर्थः। समीचीनं। चियधातोः क्तिन् प्रत्यये सति चित्तिः इति सिद्ध्यति। चियधातोः चित् चियधातुः नैव चित् चित् एतद् भिन्नः एव धातुः स्वीकर्तव्यः, चित् इति धातुः। एवं वा न वा? चित्तम् इत्यत्र मूलधातुः कः स्वीकृतः? इतः मध्ये तकारद्वयेन श्रोतव्यं च, तकारद्वयस्य तत्र श्रवणम् अस्ति खलु इत्यतः। चित् चित् धातुः अस्ति किल, चित् धातुः चिति चिति संज्ञाने इत्यपि एकः धातुः अस्ति खलु। अतः तस्मात् चिति चिति इति धातोः अपि धातोः क्तिन् प्रत्यये चिन्तनम् इत्यादीनि चिन्ता इत्यादीनि रूपाणि येन सिद्ध्यन्ति तत्र चिति इत्येव धातुः चिति संज्ञाने इति, अथवा अर्थान्तरे अपि भवितुमर्हति, गणान्तरे द्रष्टव्यम्। अतः तस्मात् क्तिनि सति चित्ति इति रूपं भवति, क्ते प्रत्यये सति चित्त इति प्रयोगः भवति। अस्तु, चित्तम् अथवा चित्तिः इति। तर्हि तत्र प्रायशब्दस्य अर्थः कः? पापं। चित्तम् अथवा चित्ति इत्यस्य शब्दस्य अर्थः कः? विशोधनम् इति स्मृतौ उच्यते। समीचीनम्। आम्, तर्हि प्रायस्य चित्तिः इति लौकिकविग्रहः। अलौकिकविग्रहः कथं? प्राय ङस् चित्ति सु। समीचीनम्। अत्र समासः प्रातिपदिकसंज्ञा सुबलुक् प्राय चित्ति इत्यवस्थायां प्रायस्य चित्ति चित्तयोः इत्यनेन सुडागमः प्रायस् चित्त प्रायस चित्ति इति। तदनन्तरं श्चुत्वेन सकारस्य शकारः लभ्यते। प्रायश्चित्ति सुसस्य ऋत्विसर्गे सति प्रायश्चित्तिः इति प्रयोगः सिद्ध्यति। तदनन्तरं प्रायश्चित्तम् इति नपुंसकलिङ्गे पूर्ववदेव समासादिकं तदनन्तरं सुडागमः श्चुत्वविधानात् परं प्रायश्चित्तं सु अं पूर्वरूपादिकं कृत्वा प्रायश्चित्तम् इति रूपं सिद्ध्यति इत्यर्थः। एवं किल। अग्रे उच्यते वनस्पतिरिति। मूले उक्तं वनस्पतिरित्यादि नाम अन्येपि शब्दाः एतादृशाः यदि दृश्यन्ते ते अत्र निवेशनीयाः। आकृतिगणोऽयं नाम एवं जातीयाः, आकृत्या एवं जातीयाः अन्येपि नाम आकृत्या एतत्सदृशाः अन्येपि शब्दाः यदि केऽपि सन्ति तेऽपि अत्र निवेशनीयाः। यथा वनस्पतिः। तर्हि तत्र वनस्य पतिः इति विग्रहः। एवं किल। वृक्ष इत्यादीनां वनस्पति इति व्यवहारः भवति। अतः वनस्य पतिः इति विग्रहे सति तत्र अस्मिन् गणे अस्य शब्दस्य अन्तर्भावत्वात् सुट् निपात्यते। वनस् पति मेलनेन वनस्पति इति रूपं सिद्धं भवति इत्यर्थः। एवं किल। आकृतिगणोऽयं तेन व्याख्याता कथे व्याख्याता विशेषं कथयन्नस्ति। तेन परश्शतानि तेन क्षन्तव्य तेन शतात्पराणि परश्शतानि इत्यादि सिद्धम् इति अस्ति। नाम शतात्पराणि इति विग्रहे परश्शतानि इत्यादीनि रूपाणि अपि सिद्ध्यन्ति इति। एवं खलु। तत्त्वबोधिनीकारः अपि कथयति तेन शतात्पराणि परश्शतानि कार्याणि इत्यादि सिद्धं। सुप्सुप इति वा पञ्चमी इति योगविभागाद्वा समासः क्व परश्शतानि इत्यत्र यस्य विग्रहः क्रियते शतात्पराणि इति तत्र सुप्सुपा इत्यनेन अथवा पञ्चमीति योगविभागेन समासः वक्तव्यः। तत्त्वबोधिनीकारः कथयति राजदन्तादित्वात् शतशब्दस्य परनिपातः पारस्करादित्वात् सुटु इति। तदेव अत्र किमुक्तं बालमनोरमाकारेण तु एतावदेव उक्तं किं तेन शतात्पराणि परश्शतानि इत्यादि सिद्धं। तत्र कः समासः इत्यादि तु तत्र तत्त्वबोधिनीकारेण स्फुटीकृतः एव।
परश्शतानि कार्याणि भवन्ति भो मम तु आदिनं। तादृशसन्दर्भे एतस्य तत्र एतादृशप्रयोगाणां तत्र वयं सिद्धिं कर्तुं शक्नुमः। अत्रापि सूडागमः अस्ति मध्ये, सः अस्मिन् गणे अन्तर्भावादेव कर्तव्यः। परशत इत्यवस्थायां सुट् तस्य च्युत्वेन शकारः, अतः परश्शतानि इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रे किमुच्यते मूले? इति समासाश्रयविधिप्रकरणम्। व्याख्यात्र किमुच्यते? इति वासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमायां समासाश्रयविधिप्रकरणं समाप्तम्। एवञ्च समासप्रपञ्चः अपि सम्पन्नः। एवञ्च अस्य प्रकरणस्य अन्तिमः 35 पाठः अपि सम्पन्नः। एवञ्च मित्राणि, यैः भवद्भिः आन्तम् अयं पाठः श्रुतः, महत्तपः भवद्भिः आचरितम् इत्येव कथयामि। समासप्रकरणस्य एषा यात्रा समर्थः पदविधिः इति सूत्रादारभ्य एतावत्पर्यन्तम् अस्माभिः सम्पादिता। तत्र व्याख्यापूर्वकं पङ्क्तिशः समन्वयनं कुर्वन्तः वयम् एतत् प्रकरणं समग्रमपि समासप्रकरणं पठितवन्तः। सर्वोऽपि विषयः युगपत् बुद्धौ सर्वस्यापि तिष्ठेत् इति नास्ति। यः कोऽपि नास्ति अस्मिन् जगति, मानवेषु तु यः कोऽपि नास्ति। कस्यचित् ईषद्वा विस्मरणं दोषादिकं सर्वं जायते एव। तथापि सत्याम् आवश्यकतायां पुस्तकम् उद्घाट्य वयं तं विषयम् अवगन्तुं यथा शक्नुयाम, अथवा दृष्टे प्रयोगे तत्र पठितं विषयं स्मृत्वा आम् अस्य समासव्यवस्था एवं रीत्या वर्तते इति तत्र किञ्चिद्वा तस्य अर्थं ज्ञातुं वयं शक्नुयाम यदि, तर्हि निश्चयेन अस्माकं स्वाध्यायस्य साफल्यं भवति। अतः एतावत्पर्यन्तं समासप्रकरणं, समासप्रपञ्चनं सर्वमपि समाप्तं भवति। इतः परं वयम् अग्रे तद्धितप्रकरणे प्रवेक्ष्यामः। अतः अद्यतनपाठस्य अत्रैव उपसंहरणं क्रियते। मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः।